श्री गुरुभ्यो नमः। अथ शुक्लयजुर्वेद काण्वशाखीय ओषधी सूक्तम्। ॐ या ओषधीः पूर्वा जाता देवेभ्यस्त्रियुगं पुरा मणैनु बभ्रूणामहग्गे शतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहाः अधा शतक्रत्वो यूयमिमं मे अगदं कृत ओषधीः प्रतिगृह्णीत पुष्पावतीः प्रसूवारीः अश्वा इव जजित्वारीर्वीरुधः पारयिष्ण्वाः ओषधीरिति मातरस्तद्वो देवीरुपब्रुवे सणेयमश्वङ्गां वास आत्मानन्तव पूरुष अश्वत्थेवो निषदानं पर्णेवो वसतिष्कृता गोभाजयित्किलासथ यत्सनवथ पूरुषम् यत्रौषधीः समग्मातराजानः समीता इव विप्रः स उच्यते भिषग्रक्षोहामी वचातनः अश्वावती सोमावती मूर्जयन्ती मुदोजसम् आवित्सि सर्वा ओषधीरस्मा अरिष्टतातये उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते धनज्ञे सनिष्यन्तीनामात्मानन्तव पूरुष।